वक्रतुण्डमहकायकोटिसूर्यसमप्रभा निर्वीघ्रङ् कुरु मे देव सर्वा कार्येषु सर्वदा गणपतये नमः ॐ गं गणपतये नमः गणपतये नमः गं गणपतये नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजन् प्रसन्नवदनम् ध्यायेत्सर्वा विघ्नोपशान्तये चाननम् भूतागणादिसेवितन् कपितचम्बूफलसारभक्षितम् उमासुतम् शोकाविनाशकारणम् न माविध्नेशापादपङ्कजन् मूषिकवाहनमोदकहस्ता चामरकर्ण वामनरूपमहेश्वरपुत्रा वामनरूप महेश्वर पुत्रा विघ्नो विनायक पाद नमस्ते गणानान् त्वम् गणपति गन्धवामहे कवीनामुपमश्रवस्तमन् ज्येष्ठाराजं ब्रह्मणां ब्रह्मणस्पदाेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति प्रचोदयात् अगजानन पद्मार्गं गजानन महार्मिशम् अनेकदन्तं भक्तानाम् उपास्महे ど